मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते वदैत्यकं नथासुभासुनाशकं नमामि तं विनायकम्। नथेतराधिभीकरं नवोदितार्कभास्वरं नमः सुरारिनिर्जरं नतादिकापदुद्धुरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्कनं निरस्तदैत्यकुञ्जरं धरेतरोदरं वरं वरेभवक्त्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनातिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम् प्रपञ्चनाशभीषणं धनञ्जयाधिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तिदन्तकान्तिमन्तकान्तिकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम् हृदं तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। महागणेशपञ्चरत्नमाधरणे योऽन्वहं प्रजल्पतिप्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषतां सुशाहितीं सुपुत्रतां समाहितायु अष्टभूतिमभ्युपैति सोऽचिरात्।